सीता शक्ति श्रीमद्रामायणं श्रीरामचंद्र प्रीत्यर्थे जपे विनियोगा अतध्यानं ध्यायेदाजानुभावं भूतशरदर्शं पद्मपद्मासनस्थं प्रीतं वासोपसानं नवकमलदलनेत्रं प्रसन्नं वामान्धारूढसीतां मुखकमलमिदलोचनं नीरदाभं ज्ञानालङ्कारदीप्तं ददतमुरुजटां मण्डलं रामचन्द्रम् इति ज्ञानं चरितं रघुनाथस्य शतकोटिप्रवेश्वरम् एकैकमक्षरं पूषां महापातकनाशनं व्याघ्रादिलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामकुटमण्डितं सासीतूणधनुर्बाण पाणिं दत्तं जरान्तकं स्वलीलया जगत्त्रातुम् आविर्भूतं जगद्विभुं रामरक्षा पडेताज्ञा पापग्निं सर्वकामदां शिरो मे राघवक्फातु कालं दशरथात्मजा कौसल्येयो दृशो पातु विश्वामित्र प्रियश्रुति ज्ञानं पातु मम भद्राता मुखं सौमित्रिवत्सलः जिह्वा विद्यानिधिं पातु कण्ठं भरतवन्दिता स्कन्धौ दिव्यायुधः पातु बुधो भग्नेशकार्मुकः करो सीतापतिः पातु हृदयं रामदग्नजित् मध्यं पातु वरद्वंशी नाभिं जाम्बवताश्रयः सुग्रीवेशगणिः पातु सत्तिनी हनुमत्प्रभुः ऊरुरपुत्रमः पातु रक्षकुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादौ विभीषणश्रीतः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाय सुकृतिपदे सचिवायुसुखी पुत्री विजयी विनयी भवेत् पातालभूतलौ व्योम चारिणं जन्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिर्मुक्तिं च विन्दति जगज्जैत्र्यैकमन्त्रेण रामनामाभिरक्षितम् यः कण्ठे धारयेत् तस्य तरस्तः सर्वसिद्धयः वज्रमञ्जरनामेतं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामि महामनः तथा विद्वान् प्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदाम् अभ्यामश्रीलोकानां रामः श्रीमान् सनः प्रभुः करुणो रूपसम्पन्नौ सुकुमारो महाबलो कुण्डलीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ पदमूलाशिषौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षाकुलनिहन्तारौ प्रायेतानो रघुत्तमा आतसज्जधनुषा विशुस्पृशा रक्षया सुगनिसङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणा अग्रतः पति सदैव गच्छताम् सन्नद्धकवची खड्गी चापबाणोदरो युवा गच्छन्नमो रथोऽस्माकं रामं पातु स लक्ष्मणः रामो दाशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेदयज्ञेशः पुराण पुरुषोत्तमः जानकी वल्लभ श्रीमान् अप्रमेय पराक्रमः इत्येतानि जपे नित्यं मद्भक्तः श्रद्धयान्वितः
अश्वमेधादिकं पुण्यं सम्प्राप्तो न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं सुमन्दिनामवेदैवे न ते संसारिणो नरः रामं लक्ष्मणं पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं प्रकारणवं गुणनिधिं विक्रमप्रियं धार्मिकं राजेन्द्रं सत्यसङ्गं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणायं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम वरदात्र राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता भक्ता रामचन्द्रः स्वामी रामो वत्सः रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर् नान्यं जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजः पुरतो मारुतिः यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रघुवीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवा